Hare Krishna, everyone. I will be now reciting Aditya Hridaya Stotram in praise of Surya Devata, which is coming in Ramayana, which is said by Agastya Mahamuni to Lord Rama. Tato yuddha parishrantam samare chintaya stitham Ravanam chagrato drishtva yuddhaya samupastitam दैवतैश्च समागम्य द्रष्टुम् अभ्यागतोरणम् उपागम्याब्रवीद्रामम् अगस्त्यो भगवान् ऋषिः राम राम महाबाहो शृणु गुह्यं सनातनम् येन सर्वानरीन् वत्स समरे विजयिष्यसि आदित्य हृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपेन्नित्यम् अक्षय्यं परमं शिवम् सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनम् चिन्ताशोकप्रशमनम् आयुर्वर्धनम् उत्तमम् रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरम् सर्वदेवात्मको ह्येष तेजस्वी रश्मिभावनः येष देवासुरगणान् लोकान् पाति गभस्तिभिः येष ब्रह्मा च विष्णुश्च शिवस्कंद प्रजापतिः महेन्द्रो धनदकाल यमः सोमो ह्यपां पतिः पितरो वसवः साध्या यश्विनौ मरुतो मनुः वायुर्वनी प्रजा प्राण ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्य खगपूषा गभस्तिमान् सुवर्णसदृशो भानु हिरण्यरेता दिवाकरः हरिदश्व सहस्रार्ची सप्तसप्तिर्मरीचिमान् तिमिरोन्मथनः शम्भो त्वष्टामार्ताण्ड अंशुमान् हिरण्यगर्भ शिशिरा तपनो भास्करो रविः अग्निगर्भोऽभिते पुत्र शङ्कः शिशिरनाशनः व्योमनाथस्तमो भेदी ऋग्यजुस्साम पारगः घनवृष्टिरपां मित्र विन्ध्यवीथि प्लवंगमः आतपी मंडली मृत्यु पिंगलः सर्वतापनः कविर्विश्वो महातेजा रक्तः सर्वभवोद्भवः नक्षत्रग्रहताराणाम् अधिपो विश्वभावनः तेजसाम् अपि तेजस्वी द्वादशात्मन् नमोऽस्तुते नमः पूर्वाय गिरये पश्चिमायाद्रये नमः ज्योतिर्गणानां पतये
दिनाधिपतये नमः। जयाय जयभद्राय हर्यश्वाय नमो नमः। नमो नमः सहस्रांश आदित्याय नमो नमः। नम उग्राय वीराय सारंगाय नमो नमः। नमः पद्मप्रबोधाय मार्तांडाय नमो नमः। ब्रह्मेशानाच्युतेशाय सूर्यायादित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः। तमोघ्नाय हिमग्नाय शत्रुघ्नाय अमितात्मने कृतघ्नघ्नाय देवाय ज्योतिषां पतये नमः। तप्तचामीकराभाय वह्नये विश्वकर्मणे नमस्तमोभिनिघ्नाय रुचये लोकसाक्षिणे नाशयत्येष वै भूतं तदेव सृजति प्रभुः पायत्येष तपत्येष वर्षत्येष गभस्तिभिः येष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः येष एवाग्निहोत्रं च फलं चैवाग्निहोत्रिणाम् वेदाश्च क्रतवश्चैव क्रतूनां फलं येव च यानि कृत्यानि लोकेषु सर्व एष रविप्रभुः येन मापत्सु कृच्छ्रेषु कान्तारेषु भयेषु च कीर्तयन् पुरुष कश्चित् नावसीदति राघव पूजयस्वैनमेकाग्र देवदेवं जगत्पतिं एतत् त्रिगुणितं जप्त्वा युद्धेषु विजयिष्यसि अस्मिन् क्षणे महाबाहो रावणं त्वं वधिष्यसि एवम् उक्त्वा तदागस्त्य जगाम च यथागतम् एतत् श्रुत्वा महातेजा नष्टशोको भवत्तदा धारयामास सुप्रीत राघव प्रयतात्मवान् आदित्यं प्रेक्ष्य जप्त्वा तु परं हर्षम् अवाप्तवान् त्रिराचम्य शुचिर्भूत्वा धनुरादाय वीर्यवान् रावणं प्रेक्ष्य हृष्टात्मा युद्धाय समुपागतम् सर्वयत्नेन महता वधे तस्य धृतोऽभवत् अतरवीरवदन्निरीक्ष्य रामं मुदितमना परमं प्रहृष्यमाणः निशिचरपति संक्षयं विदित्वा सुरगणमध्य गतो वचस्त्वरेति हरे कृष्ण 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 हरे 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 राम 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 हरे हरे।